नमस्कारः। नमस्कारः। पद्मावती कुत्र अस्ति? इदानीं नास्ति प्रायः, इदानीम् आगच्छति। आगतवती। नमस्कारः। नमस्कारः। तत्र न दृश्यते। प्रणामः। हरे कृष्ण। अस्तु, श्रूयते किम्? श्रूयते। भवतां दर्शनं न भवति अत्र। किम् अत्र समस्या अस्ति वा भवत्सु समस्या अस्ति वा इति प्रश्नः। अहं किं तत्र दर्शनपथं गच्छामि? आम्। एवं वा? अस्तु, तावत् अस्तु। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमुदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तग्वहकं सत्यं परं धीमहि यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रीगुरुभ्यो नमः। चतुर्थाध्याये शौनकादयः सूतपुराणिकं पृच्छन्ति। अयि भोः, कथं वेदव्यासः श्रीभागवतं विरचयामास, किमर्थं विरचयामास? एकः प्रश्नः। स्वेन विरचितं श्रीमद्भागवतं शुकाय प्रादात्, परन्तु शुकः कथं वा भागवतं स्वीचकार? कुत इति चेत् सः यत्र कुत्रापि न अवेक्ष्यते, अवधूतशिखामणिः सः, मनुष्याणां मध्ये न दृश्यते। साक्षात् पिता वर्तते वेदव्यासः, अथापि पितुः सन्निधौ अपि सः न तिष्ठति। एकान्तप्रियः, गूढः मूढः इव सर्वत्र उन्मत्तमूकबधिरवत् सञ्चारशीलः। अस्तु, वेदव्याससकाशात् सः भागवतं स्वीचकार इति स्वीकुर्मः, परन्तु सः 7 दिवसपर्यन्तम् एकत्र उपविश्य परीक्षित राजाय कथम् उपदिदेश? अपि च गजसाह्वये नाम हस्तिनपुरे तस्य दर्शनं जनानां कथम् अभूत् इत्येवं प्रश्नाः, 5 प्रश्नाः पृष्टाः। षष्ठप्रश्नः पृच्छ्यते 6 श्लोके। कथं वा पाण्डवेयस्य
राजर्षेर्मुनिना सह संवादः समभूत्तात् तत्र यत्रैषा सात्वती श्रुतिः। पाण्डवेयः परीक्षितराजः परीक्षिन्नामक नृपस्य राजर्षेः अयं राजर्षिः वर्तते। अनेन एतादृशा मुनिना शुकेन सह कथं वा संवादः समभूत् इति एकः प्रश्नः। यतः अयं येन केनापि संवादं कर्तुं नेच्छति। कांश्चन वयं समाजे पश्यामः खलु, केचन सर्वेषां सन्निधौ सम्भाषणादिकं कुर्वन्ति, स्वस्य अभिप्रायं स्वस्य पाण्डित्यम् अन्येषु प्रदर्शयति, एवं तान् प्रति उपदिशति, सर्वं करोति। कश्चन एकान्तप्रियः किं करोति? केवलम् एकान्ते स्थितः स्वात्मनः एव उद्धारं करोति, अन्येषाम् उपदेशादिकं न किमपि करोति। अयञ्च शुकः एतादृशे विभागे अन्तर्भवति। सः यस्य कस्यापि सन्निधौ स्थित्वा स्वेन यद्विदितं तस्य सर्वस्य वचनादिकं न करोति। एतादृशः कथम् एतेन राज्ञा परीक्षिता सम्भाषणं चकार। पाण्डवेयस्य राजर्षेः, पाण्डवेयः इति कथं भवति? पाण्डवानां गोत्रापत्यं पुमान् पाण्डवेयः। पाण्डवानां गोत्रापत्यं पुमान्, गोत्रापत्यं पुमान् नाम पाण्डवानां गोत्रे आगतवान् अस्ति अयं परीक्षितः। सः राजर्षिः। ऋषयः त्रिविधाः: राजर्षयः, ब्रह्मर्षयः, देवर्षयश्चेति। अन्येपि काण्डऋषिप्रभृतयः भवन्ति, मुख्यतः ऋषयः त्रिविधाः। तत्र क्षत्रियाः यदि आत्मतत्त्वज्ञानं प्राप्नुवन्ति ते राजर्षयः इत्युच्यन्ते। ब्राह्मणाः यदि आत्मतत्त्वं विजानन्ति अथवा वेदद्रष्टारो भवन्ति ते तु ब्रह्मर्षयः इत्युच्यन्ते। एवं देवेषु नारदप्रभृतयः ये ऋषयो भवन्ति, देवस्वभावाः, ते तावत् देवर्षयः इत्युच्यन्ते। प्रकृते एषः राजर्षिः भवति परीक्षित्। पाण्डवेयस्य राजर्षेः मुनिना सह, अयं मुनिः मननशीलः मुनिः इत्युच्यते। तेन संवादः कथं समभूत्? यत्र एषा सात्वती श्रुतिः, यत्र यादृशे संवादे एषा सात्वती श्रुतिः, श्रीमद्भागवतरूपा भगवद्विषयिणी श्रुतिः आगता, तादृशभागवतं भागवतरूपसंवादः कथं येषु समजायत इति शङ्का। यद्यपि श्रीमद्भागवतः न श्रुतिः, भागवतं यद्वर्तते तत् स्मृतिः। श्रुतिः इत्युक्ते अपौरुषेयवाणी इत्युच्यते, परन्तु अत्र भागवतं सात्वती श्रुतिः इति उच्यते। अत्र श्रुतिः इति शब्दस्य श्रवणगोचरम् इत्येव अर्थः। सात्वती नाम सात्वतो नाम भगवान् कृष्णः, सात्वती नाम तस्य सम्बन्धी। सात्वतां पतिः इति प्रयोगः अस्ति खलु, तद्वत् सात्वन्तः सज्जनाः तेषां सम्बन्धिनी वा सात्वती, तथा च सज्जनसम्बन्धिनी अथवा भगवतः श्रीकृष्णस्य सम्बन्धिनी एषा श्रुतिः नाम श्रवणविषयभूता विषयततिः यत्र समभूत्, यस्मिन् संवादे समभूत्, तादृशः संवादः अनयोः परीक्षित् शुकयोः कथं वा सञ्जातः? अय्वोः, राज्ञा साकं सम्भाषणं कर्तुं सर्वे इच्छन्ति, अतः परीक्षिता साकं संवादाय शुकः आगतवान् इति स्वीकुरु इति चेत् शुकः तादृशः नास्ति। सद्गोदोहनमात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागः तीर्थीकुर्वन् तदाश्रमम्। अस्य स्वभावः एवमस्ति। सः नाम एषः शुकः यस्मिन् कस्मिन्नपि गृहे अल्पं केवलं कालं तिष्ठति। यावत् कालं तिष्ठति गोदोहनमात्रं हि तिष्ठति। अयम् अभिप्रायः। गोदोहनकालः नाम एकस्याः गोः दोहनाय नाम क्षीरस्य स्वीकाराय यावान् कालः अपेक्षितः सः कालः गोदोहनकालः इत्युच्यते। गोदोहनकालो नाम गोः दोहनाय यावान् कालः अपेक्षितः। बहुशः 4 निमेषाः गोदोहनकालः इत्युच्यते।
अयं शुकः अवधूतः भिक्षुः अर्थात् सः स्वयं पाकादिकं न करोति। यदा तस्य बुभुक्षा जायते तदा किं कर्तव्यं तेन? भिक्षार्थं यत्र कुत्रचित् गृहे तिष्ठति। शुकः आगतवान् इति प्रीत्या भक्त्या च गृहस्थाः तं प्रति भिक्षान्नं ददति। स च तेनैव जीवनं यापयति इति स्थितिः। परन्तु सः एकं गृहं गच्छति, गृहे तिष्ठति, तत्र किञ्चित् भगवन्नाम पठति, हरये नमः इति पठति इति स्वीकुर्मः। तदा गृहस्थाः एकेपि गृहात् नागच्छन्ति। तदा सः येषां भिक्षादाने इच्छा नास्ति इति कृत्वा उत्तरत्र न गच्छति, अथवा गृहे कोऽपि नास्ति इति कृत्वापि उत्तरत्र न गच्छति। सः तत्र किञ्चिदिव अवेक्षते। अवेक्षा नाम प्रतीक्षां करोति। किमिति प्रतीक्षां करोति इति चेत्, गृहे स्यात् कश्चन, काचन स्त्री स्यात्, सा च इदानीं गोदोहनाय गतवती स्यात्। गोदोहनं कृत्वा सा आगत्य भिक्षां ददाति, क्षीरं वा ददाति। यदि अहम् इदानीमेव उत्तरत्र गच्छेयं तर्हि एतस्याः अनन्तरं महद्दुःखं जायते। भिक्षु स्वयं शुकः समागतः, तस्य भिक्षादानाय मम अदृष्टविशेष एव नास्ति, कीदृशी दौर्भाग्यशालिनी अस्मि इति खिद्यति सा। एवं तस्याः दुःखं मा भूत्, भिक्षादानस्य पुण्यभाक् सा स्यात् इति भिक्षुधर्मः कश्चन अस्ति। तथा च भिक्षुकाणामपि अयं धर्मः अस्ति। भिक्षार्थं गत्वा तत्र भिक्षान्नं यः कोऽपि न ददाति चेत् तत्र गोदोहनकालः तावत् प्रतीक्षणीयः। गोदोहनकालः इत्युक्ते यदि सा स्त्री स्वस्य पुत्राय शिशवे क्षीरपानं कुर्वन्ती स्यात् तदा मध्ये त्यक्त्वा आगन्तुं न शक्यते। तावत् कालं प्रतीक्षणम् एतेन कर्तव्यम् इति तस्य भावः। एवं केवलं सः तिष्ठति, अनन्तरं कुत्र गतवान् इत्येव येन केनापि न ज्ञायते। तादृशः अयं पुरुषः वर्तते शुकः। सः 7 दिवसपर्यन्तं कथं वा तेन संवादम् अकरोत्। सः शुकः गृहेषु गृहमेधिनां गृहस्थानां गृहेषु भवनेषु गोदोहनमात्रं, गोः दोहनाय यावान् कालः अपेक्षितः सः गोदोहनकालः तावत् कालं यावत् अवेक्ष्यते, प्रतीक्षते। कः? महाभागः, महाभाग्यशाली शुकः। सः अनन्तरम् अन्यत्र गच्छति। यद्यपि तस्य उदरभरणाय सः अन्यत्र न गच्छति। भिक्षास्वीकारः किमर्थं शुकस्य इति चेत्, एवं गम्यते चेत् तत्र गृहं शुद्धं भवति इति तेषां गृहस्थानाम् उपरि प्रीत्या सः गच्छति। तीर्थीकुर्वन् तदाश्रमं तेषां गृहस्थानां गृहम्, आश्रमो नाम गृहः, तादृशगृहं तीर्थीकुर्वन् पवित्रीकुर्वन् अयं गोदोहनमात्रं तावत् गृहेषु अवेक्षते। तादृशः अत्र कथं 7 दिवसपर्यन्तं स्थितवान्? कथं वा राज्ञा सह संवादः तावत् दीर्घकालिकः समभूत् इति शङ्का। गोदोहनमात्रम् इत्यस्य विग्रहवाक्यं कथं? गोः दोहनं गोदोहनं, गोदोहनं केवलं गोदोहनम् इति गोदोहनमात्रम्। अत्र गोदोहनम् इति शब्दस्य यद्यपि गोः दोहनरूपा क्रिया अर्थः, परन्तु गोदोहनशब्दः लक्षणया गोदोहनक्रियावच्छिन्नं कालं वक्ति। तथा च गोदोहनक्रियायै यावत् न्यूनः कालः अपेक्षितः तावान् कालः गोदोहनशब्दार्थः। गोदोहनमात्रं नाम तावत् कालं केवलम् इत्यर्थः। गृहेषु गृहमेधिनः इत्युक्ते गृहस्थधर्मः एव मोक्षदायकः इति चिन्तनपुरस्सरं गृहस्थधर्मेषु रताः। गृहम् एव मेधः येषां शीलम् अस्तीति ते गृहमेधिनो भवन्ति। मेधो नाम यज्ञः। तथा च गृहस्थाश्रमे गृहस्थाश्रमकर्मनिर्वाहः, यज्ञयागादिकरणम्, अतिथिपूजा इत्यादि आतिथ्यदानम् इत्यादि कर्म एव येषां मोक्षसाधकम् इति भावः ते गृहमेधिनः भवन्ति। तेषां गृहमेधिनाम् इत्यर्थः। अथवा गृहमेधो नाम वैश्वदेवः। नाम वैश्वदेवो नाम कः? गृहे पाकः जायते खलु, अन्नादिपाकः। पाकानन्तरं भक्षणात् प्राक् तस्य पाकस्य अग्नौ होमः कर्तव्यः, अन्यथा तु तस्य अन्नस्य भक्षणयोग्यता एव न भवति।
यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषीः कृष्णः गीतायां वदति यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः इत्यारभ्य कृष्णः वदति भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात् ये तु स्वस्य उदरपूरणाय इति कृत्वा भोजनादिकं सिद्धं कुर्वन्ति पचन्ति गृहे ते तु अनन्तरम् अन्नं न भुञ्जते ते तु अघं पापं भुञ्जते तर्हि कथं पाकः कर्तव्यः इदञ्च अग्नौ भगवते निवेदनाय इति यज्ञार्थं तत्र पाकादिः कर्तव्यः यज्ञं कृत्वा अग्नौ भगवन्तम् आवाह्य तत्र वैश्वदेवः इति कश्चन प्रक्रिया कश्चन यागक्रमः अस्ति पाकनिर्माणार्थं येषां देवानाम् अनुग्रहः अपेक्षितः सूर्यस्य इन्द्राग्न्योः वनस्पतिपतिसोमस्य धन्वन्तरेः येषां सर्वेषाम् अनुग्रहः अपेक्षितः तेषां सर्वेषामपि आहुतिं दत्वा तदनन्तरं भोजनं स्वीकर्तव्यं तदा तदन्नं किं भवति यज्ञशिष्टं भवति यज्ञात् अवशिष्टं यदस्ति यज्ञशिष्टं तस्य अशनं ये कुर्वन्ति यज्ञशिष्टाशिनः ते सर्वकिल्बिषैः मुच्यन्ते इति कृष्णस्य वचनस्य तात्पर्यमस्ति तथा च एतादृशवैश्वदेवरूपः पाकयज्ञः केन कर्तव्यः न सन्यासिना कर्तव्यः सन्यासी तावत् स्वयं पाकादिकं न करोति गृहस्थः एवं पाकयज्ञं कृत्वा नाम औपासनवैश्वदेवादिकं कृत्वा भिक्षवे भिक्षां ददाति ब्रह्मचारिणेपि स्वयं पाकादिः नास्ति गृहस्थः एव तं भोजयति अतः गृहमेधा केन क्रियते केवलं गृहस्थेन अतः गृहस्थाः गृहमेधिनः इति उच्यन्ते गृहमेधः येषामस्ति इति गृहमेधिनः अश्वमेधः इतिवत् गृहमेधः इति कश्चन यज्ञः गृहमेधिनां गृहेषु सः गोदोहनमात्रं तावत् काले एव अवेक्षते किम् अवेक्षते भिक्षा दीयते वा इति निरीक्षा क्रियते प्रतीक्षा क्रियते तीर्थीकुर्वन् अतीर्थं तीर्थं सम्पद्यमानं कुर्वन् तीर्थीकुर्वन् अभूत तद्भावे च्विः इति व्याकरणे एकं सूत्रम् नाम पूर्वं तत् तादृशं नासीत् इदानीं तत् तादृशम् अभूत् इत्यर्थे च्युप् प्रत्ययः भवति यथा सः तस्य मनः विमलीकरोति इत्यस्ति अत्र विमलीकरोति नाम पूर्वं मनः अविमलम् आसीत् विमलं नासीत् इदानीं विमलं सञ्जायते इति कृत्वा विमलीकरक्रिया इति तत्र प्रयोगः अविमलं विमलं सम्पद्यमानं करोति विमलीकरोति इति एवं च्युप् प्रत्ययान्तः एषः प्रयोगः भवति तद्वदत्र तीर्थीकुर्वन् नाम पूर्वं तीर्थं नासीत् तीर्थं नाम पवित्रं नासीत् इदानीं तीर्थं सञ्जातं यदा तस्य पादनिक्षेपः तस्मिन् आश्रमे जातः अतः सः आश्रमः तेन तीर्थीकृतः नाम पूर्वम् अतीर्थः इदानीं तीर्थः सञ्जातः इति तीर्थीकृतः इति प्रयोगः तीर्थीकुर्वन् तदाश्रमं तेषां गृहस्थानाम् आश्रमं नाम गृहम् इत्यर्थः न तु आश्रमो नाम ऋषीणाम् आश्रमः इत्यभिप्राये सः प्रयोगः नास्ति आश्रमो नाम यत्र श्रमः निवार्यते तादृशस्थानम् आश्रमः तथा च शुकेन संवादः परीक्षितराजस्य कथम् अभूत् इति एकः प्रश्नः पञ्चमः षष्ठः प्रश्नः भवति शुकः एकत्र स्थितवान् इति स्वीकुर्मः परन्तु त्वया उक्तं एषः परीक्षितराजः प्रायोपवेशं कृतवान् इति तस्य प्रायोपवेशः कुतः जातः प्रायोपवेशः इति व्रतं खलु तत् उपवासव्रतं मरणपर्यन्तम् उपवासरूपं व्रतं तादृशव्रतं केन क्रियते केनचित् महान् अपराधः कृतश्चेत् तादृश अपराधस्य प्रायश्चित्तं स्वयम् अहमेव करोमि इति निश्चित्य प्राणान्तप्रायश्चित्तं ते कुर्वन्ति एतादृशप्रायश्चित्तं किमर्थम् एतेन विधीयते एतादृशं वैराग्यं कुतः तस्य आगतम् इति षष्ठं प्रश्नं पृच्छन्ति अभिमन्युं सुतं सूत प्राहुर्भागवतोत्तमं तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः ससम्राट् कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गायाम् अनादृत्याधिराट् श्रियम् अभिमन्युसुतः कः परीक्षितराजः भागवतोत्तमः सः
भगवद्भक्ताः भागवताः भगवतः इमे भागवताः भागवतेषु उत्तमः भागवतोत्तमः नाम अतिशयेन भगवत्प्रियः तादृशं भागवतोत्तमम् इमम् अभिमन्युसुतं प्राहुः ज्ञानिनः सर्वे तस्य नाम तदा तदा उच्चारयन्ति तादृशः परीक्षितराजः इति तथा प्राहुः प्रकर्षेण आहुः तं प्रकृष्टम् आहुः हे सूता तस्य जन्म गृणीहि नः तस्य महाश्चर्यं जन्म तथा तस्य कर्माणि च गृणीहि सः कथं जातवान् तस्य महाश्चर्यं जन्म तत् यतः सः जननकाले एव मरणं प्राप इति श्रूयते तस्य महाश्चर्यं जन्म वर्तते एवं तस्य कर्माणि अपि आश्चर्यभूतानि वर्तन्ते तस्य तादृशं महाश्चर्यं जन्म तथा तस्य आश्चर्यभूतानि कर्माणि तानि सर्वाणि नः नाम अस्मान् प्रति गृणीहि वदतु गृणीहि इति गृ शब्दे इति एकः धातुः गिरति इति भवति गृणाति गृणीतः गृणन्ति गृणासि गृणीतः गृणीथा गृणामि गृणीवः गृणीमः इति भवति स्नाविकरणप्रत्ययः क्रियादिषु अन्तर्भवति गृ धातुः गृ निकरणे इति अपरः धातुः गृ शब्दे इति एकः धातुः अत्र गृ शब्दे इति धातुः स्वीकर्तव्यः गृणातु गृणीतात् गृणीतां गृणन्तु गृणीहि गृणीतात् गृणीतां गृणीता इति लोट्लकारे प्रयोगः गृणीहि इति मध्यमपुरुषे एकवचनं वद इत्यर्थः नः अस्मान् प्रति गृणीहि वदतु वद कानि वदतु वद कर्माणि वद कस्य कर्माणि परीक्षितः कर्माणि निग्रहणादिरूपाणि कर्माणि वद अपि च तस्य महाश्चर्यं जन्मापि वद जन्म इति द्वितीया विभक्ति एकवचनं जन्म जन्मनि जन्मानि जन्म जन्मनि जन्मानि तस्य महाश्चर्यं जन्म महदद्भुतं जन्म वर्तते तदपि वद तं भागवतोत्तमं खलु प्राहुः अतः तस्य जन्मश्रवणेन भगवद्भक्तजन्मश्रवणेन अस्माकमपि पुण्यसम्पत्तिः भवति वद तत् किमर्थं सः प्रायोपवेशं चकार सः सम्राट् यदि कश्चन दरिद्रः स्यात् तस्य उदरपूरणं न भवति जीवनेन किम् इति वैराग्यं सम्पाद्य सः प्रायोपवेशं कर्तुम् अर्हति सः सम्राट् एषः सम्राट् नाम न केवलं राट् सम्राट् नाम अनेकेषां राज्ञां राजा वर्तते राज्ञां राजा अधिराजः चक्रवर्ती राज शब्दः सम्राज शब्दः सम्राट् सम्राजौ सम्राजः इति शब्दः कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टः गङ्गायाम् अनादृत्य अधिराट् श्रियम् अधिराट् श्रीः तस्मिन् आसीत् अधिराट् श्रीः श्रीः नाम सम्पत् अधिराट् नाम चक्रवर्ती चक्रवर्तिनः सम्पद् आसीत् तादृशीं सम्पदं सर्वां श्रियम् अनादृत्य तत्र वैराग्यं प्राप्य तस्य धिक्कारं कृत्वा एषः कस्य वा हेतोः गङ्गायां प्रायोपविष्टः केन वा कारणेन अयं गङ्गायां प्रायोपवेशं चकार कः पाण्डूनां मानवर्धनः पाण्डुवंशस्य अभिमानस्य वर्धकः अस्ति एषः पाण्डूनां मानं वर्धयति इति पाण्डूनां मानवर्धनः अत्र कुरुवंशः कुरूणाम् इति यथा उच्यते कुरूणां नाम कुरुवंशीयानाम् इत्यर्थः एवं पाण्डूनां नाम पाण्डुवंशीयानाम् इत्यर्थः रघूणां नाम रघुवंशीयानाम् इत्यर्थः अतः पाण्डूनां नाम पाण्डुवंशीयानां मानम् अभिमानं गर्वं वर्धयति इति तादृशः अस्माकं कुले ईदृशः सञ्जातः परीक्षित् इति सर्वे पाण्डुवंशीयाः अभिमानपुरस्सरं वदन्ति तादृशः एषः सम्राट् गङ्गायां प्रायोपविष्टः कस्य वा हेतोः केन वा हेतुना किं निमित्तं कस्य हेतोः कस्माद् हेतोः कस्मिन् हेतौ इत्येवं सप्तसु विभक्तिषु अपि हेतुशब्दः प्रयोक्तुं शक्यः इति पाणिनिः आह अतः कस्य हेतोः नाम केन हेतुना इत्यर्थः केन हेतुना प्रायोपविष्टः प्रायोपवेश इति व्रतं आन्तं मरणान्तम् निराहारः तादृशव्रतं तेन किमर्थं स्वीकृतं कुत्र गङ्गायां गङ्गायां नाम गङ्गातीरे इति वा गङ्गायाः मध्ये इति वा
तत्र प्रायोपवेशः किमर्थं कृतः इति एषः प्रश्नं पृच्छति। अत्र अद्य स्थगयामः। श्वः एकादशी अस्ति, परश्वः द्वादशी, तत्र परीक्षा भवति उभयोः दिनयोः, अतः पाठः न भवेत्। अनन्तरम् इदानीं दिवसद्वयमतीत्य तृतीये दिवसे प्रपरश्वः किञ्चित् पाठयामः, त्रयोदश्यां। प्रपरश्वः। प्रपरश्वः। धन्यवादः। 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 Мавати, я запишу сейчас, через несколько минут я запишу эти из Бхагавад-гиты стихи. Мгм. Хорошо? Хорошо, вы запишите только контекст, остальное все равно Контекст. Прабху записать. Да. Хорошо, Окей. спасибо большое. 4, да, я Слава сделал? Кришна. Мгм. Да, давайте, чтобы мало ли там вы когда прилетите тоже в радость. Некогда будет. Мгм. Напоминаю, завтра. Мгм. Хорошо. Спасибо. Харе Харе Кришна. Харе Кришна. Харе Кришна. Харе Кришна.